ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्मात् सर्वं समुत्पन्नं चराचरमिदं जगत् इदं नमो न तेषाय तस्मै कारुण्यमूर्तये। श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे நமஹ. ஸ்ரீ வேதவியாசர் வேதத்துடைய பொருளை எல்லாரும் தெரிஞ்சுக்கிறதுக்காக அஷ்டாதச புராணங்கள் 18 மகா புராணங்கள் அவர் சுலபமான சம்ஸ்கிருதத்துல நமக்கெல்லாம் பண்ணி கொடுத்திருக்கார். அதுல ஒரு புராணம் ஸ்ரீ சிவ மகா புராணம். பிராமம் பாத்மம் வைஷ்ணவம் ச சைவம் பாகவதம் ததா அப்படின்னு ஆரம்பிக்கிற ஒரு ஸ்லோகத்து பிரகாரம் அந்த சைவம்னு சொல்லப்படுற சிவ மகாபுராணம் 18 புராணங்கள்ல 4வது ஸ்தானத்துல இருக்கு. இந்த புராணம் சற்றேறக்குறைய 23,000 24,000 ஸ்லோகம், 7 பிரிவுகளோட நல்ல விரிவா சிவபெருமானுடைய பெருமைகளை நமக்கெல்லாம் ஆச்சரியமா சொல்றது. இந்த ஸ்ரீ சிவ மகா புராணத்துடைய மூல பாராயணம் பண்றதுக்கு முன்னாடி அந்த புராணத்துடைய பெருமையை, ஒரு புராணத்துடைய பெருமை இன்னொரு புராணத்துல இருக்கும். அத போல சிவமகா புராணத்துடைய பெருமை அது மகாத்மியம்னு சொல்லுவா. அது ஸ்காந்த சனத்குமார சம்ஹிதையில இருக்கு. சம்பிரதாயமா முதல்ல ஒரு புராணத்தோட பெருமையை படிச்சுட்டு அதுக்கப்புறம்தான் மூல புராணத்தை பாராயணம் பண்றது வழக்கம். அதனால நாம ஸ்ரீ சிவபுராண மகாத்மியம் ஸ்காந்த சனத்குமார சம்ஹிதை அதை முதல்ல பாராயணம் பண்ணிட்டு அதுக்கப்புறம் ஸ்ரீ சிவமகாபுராணத்துடைய மூல பாராயணத்தை நாம பண்ண போறோம். இந்த சிவபுராண மகாத்மியம்ங்கிறது 7 அத்தியாயங்கள் இருக்கு, கிட்டத்தட்ட 400 ஸ்லோகங்கள். அது இப்போ ஆரம்பம். ஓம் ஸ்ரீ சௌனக உவாச हे हे सूत महाप्राज्ञ सर्वसिद्धान्त वित्प्रभो आख्याहि मे कथासारं पुराणानां विशेषतः सदाचारश्च सद्भक्तिर्विवेको वर्धते कथं स्वविकारनिरासश्च सज्जनैः क्रियते कथं जीवाश्चासुरतां प्राप्ताः प्रायो घोरे कलाविह तस्य संशोधने किं हि विद्यते परमायनं यदस्ति वस्तु परमं श्रेयसां श्रेय उत्तमम् पावनं पावनानां च साधनं तद्वदाधुना येन तत्साधनेनाशु शुद्ध्यात्मा विशेषतः शिवप्राप्तिर्भवेत्ताद सदा निर्मलचेतसः। सूत उवाच धन्यस्त्वं मुनिशार्दूलश्रवणप्रीतिलालसः अतो विचार्य सुधिया वच्मि शास्त्रं महोत्तमं सर्वसिद्धान्तनिष्पन्नं भक्त्यादिकविवर्धनं शिवतोषकरं दिव्यं शृणुवत्सरसायनम् कालव्यालमहात्रास विध्वंसकरमुत्तमम् शैवं पुराणं परमं शिवेनोक्तं पुरा मुने सनत्कुमारस्य मुनेरुपदेशात् परादरात् व्यासेनोक्तं तु संक्षेपात् कलिजानां हिताय च एतस्मादपरं किञ्चित् पुराणाच्छैवतो मुने विद्यते न मनःशुद्ध्यै कलिजानां विशेषतः जन्मान्तरे भवेत् पुण्यं महद्यस्य सुधीमतः तस्य प्रीतिर्भवेत् तत्र महाभाग्यवतो मुने एतत् शिवपुराणं हि परमं शास्त्रमुत्तमं शिवरूपं क्षितौ ज्ञेयं सेवनीयं च सर्वदा पठनाश्रवणादस्य भक्तिमान् नरसत्तमः सद्य शिवपदप्राप्तिं लभते सर्वसाधनात् तस्मात् सर्वप्रयत्नेन काङ्क्षितं पठनं नृभिः तथा च श्रवणं प्रेम्णा सर्वकामफलप्रदम् पुराणश्रवणाच्छम्भो निष्पापो जायते नरः भुक्त्वा भोगान् विपुलान् शिवलोकम् अवाप्नुयात् राजसूयेन यत्पुण्यम् अग्निष्टोमशतेन च तत्पुण्यम् लभते शम्भो कदा श्रवणमात्रतः ये शृण्वन्ति मुने शैवम् पुराणम् शास्त्रमुत्तमम् ते मनुष्या न मन्तव्या रुद्रा एव न संशयः शृण्वताम् तत्पुराणम् हि तथा कीर्तयताम् च तत् पादाम्बुजरजां सेव तीर्थानि मुनयो विदुः गन्तुं निःश्रेयसं स्थानं येऽभिवाञ्छन्ति देहिनः शैवं पुराणममलं भक्त्या शृण्वन्तु ते सदा
सदा श्रोतुं यद्यशक्तो भवेत् स मुनिसत्तम नियतात्मा प्रतिदिनं शृणुयाद्वा मुहूर्तकम् यदि प्रतिदिनं श्रोतुम् अशक्तो मानवो भवेत् पुण्यमासादिषु मुने श्रूयात् शिवपुराणकम् मुहूर्तं वा तदर्धं वा क्षणं च वा ये शृण्वन्ति पुराणं तन्न तेषां दुर्गतिर्भवेत् तत्पुराणं च शृण्वानः पुरुषो यो मुनीश्वर स निस्तरति संसारं दग्ध्वा कर्म महाटवीं तत्पुण्यं सर्वदानेषु सर्वयज्ञेषु वा मुने शम्भोः पुराणश्रवणा तत्फलं निश्चलं भवेत् विशेषतः कलौ शैव पुराणश्रवणादृते परो धर्मो न पुंसां हि मुक्तिसाधनकृन्मुने पुराणश्रवणं शम्भोर्नाम संकीर्तनं तथा कल्पद्रुमफलं सम्यङ् मनुष्याणां न संशयः कलौ दुर्मेधसां पुंसां धर्माचारोऽधितात्मनां हिताय विदधे शम्भुः पुराणाख्यं सुधारसम् एको अजरामरस्याद्वै पिबन्नेवामृतं पुमान् शम्भोः कथामृतं कुर्यात् कुलमेवाजरामरम् सदा सेव्या विशेषतः एतच्छिवपुराणस्य कथा परमपावनी एतच्छिवपुराणस्य कथाश्रवणमात्रतः किं ब्रवीमि फलं तस्य शिवश्चित्तं समाश्रयेत् 24,000 ग्रन्थोऽयं सप्तसंहितः भक्तित्रिकसुसम्पूर्णः शृणुयात्तं परादरात् विद्येश्वरसंहिताद्या द्वितीया रुद्रसंहिता तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका पंचम युमासंहितोक्ता षष्ठी कैलाससंहिता सप्तमी वायवीयाख्या सप्तैवं संहिता इह सप्तसंहितं दिव्यं पुराणं शिवसंज्ञकम् वरीवर्ति ब्रह्मतुल्यं सर्वोपरिगतिप्रदम् एतच्छिवपुराणं हि सप्तसंहितमादरात् परिपूर्णं पठेद्यस्तु स जीवन्मुक्त उच्यते पुमान् अज्ञानतस्तावत् भ्रमतेऽस्मिन् भवे मुने यावत् कर्णगतं नास्ति पुराणं शैवमुत्तमम् किं श्रुतैर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः शैवं पुराणमेकं हि मुक्तिदानेन गर्जति एतच्छिवपुराणस्य कथा भवति यद्गृहे तीर्थभूतं हि तद्गेहं वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च कलां शिवपुराणस्य नार्हन्ति खलु षोडशीं तावत् स प्रोच्यते पापी पापकृन्मुनिसत्तम यावत् शिवपुराणं हि न शृणोति सुभक्तितः गङ्गाद्या पुण्यनद्यश्च सप्तपुर्यो गया तथा एतच्छिवपुराणस्य समतां यान्ति न क्वचित् नित्यं शिवपुराणस्य श्लोकं श्लोकार्धमेव च स्वमुखेन पठेद्भक्त्या यदीच्छेत् परमां गतिम् एतच्छिवपुराणं यो वाचयेत् अर्थतो अनिशम् पठेद्वा प्रीतितो नित्यं स पुण्यात्मा न संशयः अन्तकाले हि यश्चैनं शृणुयात् भक्तितः सुधीः सुप्रसन्नो महेशानस्तस्मै यच्छति स्वं पदम् एतच्छिवपुराणं यः पूजये नित्यमादरात् स भुक्त्वेहा किलान् कामानन्दे शिवपदं लभेत् एतच्छिवपुराणस्य कुर्वन्नित्यमतन्द्रितः पट्टवस्त्रादिना सम्यक् सत्कारं स सुखी सदा शैवं पुराणममलं शैव सर्वस्वमादरात् सेवनीयं प्रयत्नेन परत्रेह सुखेप्सुना चतुर्वर्गप्रदं शैवं पुराणम् अमलं परम् श्रोतव्यं सर्वदा प्रीत्या भरितव्यं विशेषतः वेदेतिहासशास्त्रेषु परं श्रेयस्करं महत् शैवं पुराणं विज्ञेयं सर्वथा हि मुमुक्षुभिः शैवं पुराणमिदमात्मविदां वरिष्ठम् सेव्यं सदा परमवस्तु सदा समर्च्यं तापत्रयाभिशमनं सुखदं सदैव प्राणप्रियं विधिहरीश मुखामराणां वन्दे शिवपुराणं हि सर्वदाहं प्रसन्नधीः शिवः प्रसन्नतां यायादद्यात् स्वपदयोरतिम् इति श्रीस्कान्दे महापुराणे शिवपुराणमाहात्म्ये तन्महिमवर्णनं नाम प्रथमोऽध्यायः। ओम् अथ द्वितीयोऽध्यायः। देवराजमुक्तिवर्णनम्। शौनक उवाच सूत सूत महाभागधन्यस्त्वं परमार्थवित् अद्भुतेयं कथा दिव्या श्राविता कृपया हिनः अघौघविद्वंसकरी मनःशुद्धिविधायिनी शिवसन्तोषजननी कथेयं न श्रुताद्भुता एतत्कथा समानं न भुवि किञ्चित् परात्परम् निश्चयेनेति विज्ञातम् अस्माभिः कृपया तव के विशुध्यन् जनया कथया पापिनः कलौ वदतान् कृपया सूतकृतार्थं भुवनं कुरु। सूत उवाच
ये मानवाः पापकृतो दुराचाररथा खलाः कामादिनिरता नित्यम् तेऽपि शुध्यन्त्यनेन वै ज्ञानयज्ञः परोऽयम् वै भुक्तिमुक्तिप्रदः सदा शोधनः सर्वपापानाम् शिवसन्तोषकारकः तृष्णाकुलाः सत्यहीनाः पितृमातृविदूषकाः दाम्भिका हिंसका ये च तेऽपि शुध्यन्त्यनेन वै स्ववर्णाश्रमधर्मेभ्यो वर्जिता मत्सरान्विताः ज्ञानयज्ञेन तेनेन सम्पुनन्ति कलावपि छलच्छद्मकरा ये च क्रूरा सुनिर्दयाः ज्ञानयज्ञेन तेनेन सम्पुनन्ति कलावपि ब्रह्मस्वपुष्टा सततं व्यभिचाररताश्च ये ज्ञानयज्ञेन तेनेन सम्पुनन्ति कलावपि सदा पापरता ये शठा च दुराशयाः ज्ञानयज्ञेन तेनेन सम्पुनन्ति कलावपि मलिना दुर्भियो अशान्ता देवता द्रव्यभोजिनः ज्ञानयज्ञेन तेनेन सम्पुनन्ति कलावपि पुराणस्यास्य पुण्यम् सन्महापादकनाशनम् भुक्तिमुक्तिप्रदम् चैव शिवसन्तोषहेतुकम् अत्रैवोदाहरन्तीमम् इतिहासम् पुरातनम् यस्य श्रवणमात्रेण पापहानिर्भवत्यलम् आसीत् किरातनगरे ब्राह्मणो ज्ञानदुर्बलः दरिद्रो रथविक्रेता देवधर्मपराङ्मुखः सन्ध्यास्नानपरिभ्रष्टो वैश्यवृत्तिपरायणः देवराज इति ख्यातो विश्वस्त जनवञ्चकः सविप्रान् क्षत्रियान् वैश्यान् शूद्रांश्चापि तथा परान् हत्वा नानामिषेनैव तत्तद्धनमपाहरत् अधर्मात् बहुवित्तानि पश्चात् तेनार्जितानि वै न धर्माय धनम् तस्य स्वल्पम् चापीह पापिनः एकदैकतडागे स स्नातुम् यातो महीसुरः वेश्याम् शोभावतीम् नाम दृष्ट्वा तत्रादिविह्वलः स्ववशम् धनिनम् विप्राज्ञात्वा हृष्टाधसुन्दरी वार्तालापेन दच्चित्तम् प्रीतिमत्समजायत स्त्रियम् कर्तुम् स ताम् मेने पतिम् कर्तुम् च सा तथा एवम् कामवशौ भूत्वा बहुकालम् विजह्रतुः आसने शयने पाने भोजने क्रीडने तथा दम्पतीव सदा द्वौ तु ववृता ते परस्परम् मात्रा पित्रा तथा पत्न्या वारितोऽपि पुनः पुनः नामन्यतवजस्तेषाम् पापवृत्तिपरायणः एकदेर्ष्यावशाद्रात्रौ मातरम् पितरम् वधूम् प्रसुप्तान्यवधीदृष्टो धनम् तेषाम् तथा हरत् आत्मनीनम् धनम् यच्च पित्रादीनाम् तथा धनम् वेश्यायै दत्तवान् सर्वम् कामी तद्गतवानतः स्वभक्ष्यभक्षकः पापी मदिरापानलालतः एकपात्रे सदा भौक्षीत् सर्वेष्यो ब्राह्मणाधमः कदाचिद्दैवयोगेन प्रतिष्ठानमुपागतः शिवालयम् ददर्शासौ तत्र साधुजनावृतम् स्थित्वा तत्र च विप्रोऽसौ ज्वरेनातिप्रपीडितः शुश्राव सततम् शैवीम् कथाम् विप्रमुखोद्गताम् देवराजश्च मासान्ते ज्वरेनापीडितो मृतः बद्धो यमभटैः पाशैर्नीतो यमपुरात् बलात् तावत् शिवगणा शुभ्रा त्रिशूलाञ्चितपानयः भस्मभासित सर्वाङ्गा रुद्राक्षात् चितविग्रहाः शिवलोका समागत्य क्रुद्धा यमपुरीम् ययुः ताडयित्वा तद्धूताम् तर्जयित्वा पुनः पुनः देवराजम् समामोच्य विमाने परमाद्भुते उपवेशत यदा दूताः कैलासम् गन्तुमुत्सुकाः तदा यमपुरी मध्ये महाकोलाहलोऽभवत् धर्मराजस्तु तम् श्रुत्वा स्वालयाद् बहिरागमन्त् दृष्ट्वा चतुरो दूतान् साक्षाद्रुद्राणि वापरान् पूजयामास धर्मज्ञो धर्मराजो यथाविधि ज्ञानेन चक्षुषा सर्वम् वृत्तान्तम् ज्ञातवान्यमः न भयात् पृष्टवान् किञ्चित् शम्भोर्दूतान् महात्मनः पूजिता प्रार्थितास्ते वै कैलासमगमंस्तदा तदुर्शिवाय साम्बाय तम् दयावारिराशये धन्या शिवपुराणस्य कथा परमपावनी यस्या श्रवणमात्रेण पापीयान् अपि मुक्तिभाग् सदाशिवमहास्थानम् परम् धाम परम् पदम् यदाहुर्वेदविद्वांसः सर्वलोकोपरि स्थितम् ब्राह्मणा क्षत्रिया वैश्याः शूद्रा अन्येऽपि प्राणिनः हिंसिता धनलोभेन बहवो येन पापिना मातृपितृवधूहन्ता वेश्यागामी च मध्यपः देवराजो द्विजस्तत्र गत्वा मुक्तो भवत्क्षणात् इति श्रीस्कान्दे शिवपुराणमाहात्म्ये देवराजमुक्तिवर्णनम् नाम द्वितीयोऽध्यायः। ओम् अथ तृतीयोऽध्यायः। चञ्चुला वैराग्यवर्णनम्। शौनक उवाच
सूत सूत महाभाग सर्वज्ञोऽसि महामते त्वत्प्रसादात् कृतार्थोऽहम् पुनः पुनः इतिहासमिमं श्रुत्वा मनो मे अतीव मोदते अन्यामपि कथां शम्भोर्वद प्रेम विवर्धिनीम् नामृतं पिबतां लोके मुक्ति क्वापि सभाज्यते शम्भो कथा सुधापानं प्रत्यक्षं मुक्तिदायकम् धन्या धन्या कदा शम्भोस्त्वं धन्यो धन्य एव च यदा कर्णनमात्रेण शिवलोकं व्रजेन्नरः सूत उवाच शृणु शौनक वक्ष्यामि त्वदग्रे गुह्यमप्युत यतस्त्वं शिवभक्तानामग्रनीर्वेदवित्तमः समुद्रनिकटे देशे ग्रामो बाष्कलसंज्ञकः वसन्ति यत्र पापिष्टा वेदधर्मोञ्झिता जनाः दुष्टा दुर्विषयात्मानो निर्दैवा जिह्मवृत्तयः कृषीफलाः शस्त्रधराः परस्त्रीभोगिनः खलाः ज्ञानवैराग्यसद्धर्मम् न जानन्ति परं हिते कुकथाश्रवणाढ्येषु निरता पशुबुद्धयः अन्ये वर्णा च कुदियः स्वधर्मविमुखा खलाः कुकर्म निरता नित्यं सदा विषयिनश्च ते त्रियः सर्वा च कुटिला स्वैरिण्यः पापलालसाः कुधियो व्यभिचारिण्य सद्वृत्ताचारवर्जिताः एवं कुचलसंवासे ग्रामे भाष्कलसंज्ञिते तत्रैको बिन्दुको नाम विप्र आसीन्महाधमः स दुरात्मा महापापी सुधारोऽपि कुमार्गकः वेश्यापतिर्बभूवाथ कामाकुलितमानदः स्वपत्नीं चञ्चुलां नाम हित्वा नित्यं सुधर्मिणीम् रेमे स वेश्यया दुष्टः स्मरबानप्रपीडितः एवं कालो व्यतीयाय महांस्तस्य कुकर्मणः सा स्वधर्मभयात् क्लेशात् स्मरार्तापि च चञ्चुलाम् अध तस्याङ्गनासापि प्ररूढ नवयौवना अविशक्य स्मरावेश स्वधर्माद्विररामः जारेण सङ्गता रात्रौ रेमे पापेन गुप्ततः पतिदृष्टिं वञ्चयित्वा भ्रष्टसत्त्वा कुमार्गगाम् कदाचित्तां दुराचारां स्वपत्नीं चञ्चुलां मुने जारेण सङ्गतां रात्रौ ददर्श स्मरविह्वलाम् दृष्ट्वा तां दूषितां पत्नीं कुकर्मासक्तमानसाम् जारेण सङ्गतां रात्रौ क्रोधादुद्ध्राववेगतः तमागतं गृहे दुष्टम् आज्ञाय बिन्दुकं खलः पलायुतो द्रुतं जारो वेगतश्छद्मवान् स वै अथ स बिन्दुकः पत्नीं गृहीत्वा सुदुराशयः मुष्टिबन्धेन सन्तर्ज्य पुनः पुनरताडयत् सा नारी ताडिता भर्त्रा चञ्चुला स्वैरिणी खला कुपिता निर्भया प्राह स्वपतिं बिन्दुकं खलम् चञ्चुलोवाच भवान् प्रतिदिनं कामं रमते वेश्यया कुधीः मां विहाय स्वपत्नीं च युवतीं पतिसेविनीं रूपवत्या युवत्या च कामाकुलितचेततः विना पतिं विहारं स्यात् कागतिर्मे भवान् वदेत् अहं महारूपवती नवयौवनविह्वला कथं सहे कामदुःखं तव सङ्गं विनार्थधीः सूत उवाच इत्युक्तस्ततया मूर्खो मूढधीर्ब्राह्मणोधमः प्रोवाच बिन्दुकः पापी स्वधर्मविमुखः खलः बिन्दुक उवाच सत्यमेतत्त्वयोक्तं हि कामव्याकुलचेतसा इदं वक्ष्यामि तस्मात् ते शृणुकान्ते भयं त्यज जारैर्विहर नित्यं त्वं चेतसा निर्भयेन वै धनमाकर्षतेभ्यो हि दत्त्वा तेभ्यः परां रतिं तद्धनं देहि सर्वं मे वेश्या संसक्तचेततः महत्स्वार्थं भवे नूनं तवापि च ममापि च सूत उवाच इति भर्तृवच श्रुत्वा चञ्चुला तद्बभूश्च सा तथेऽपि भर्तृवचनं प्रतिजग्राह हृष्टधीः कृत्वैवं समयं तौ वै दम्पती दुष्टमानसौ कुकर्मनिरतौ जातौ निर्भयेन कुचेतसा एवं तयोः दम्पत्यो दुराचारप्रवृत्तयोः महान् कालो व्यतीयाय निष्फलो मूढचेतसोः अथ विप्रस्य कुमतिर्बिन्दुको वृषलीपतिः कालेन निधनं प्राप्तो जगाम नरकं खलः भुक्त्वा नरकदुःखानि बह्वहानि समूढधीः विन्धे भवत्पिशाचो हि गिरौ पापी भयङ्करः मृते भर्तरि तस्मिन् वै दुराचारेध बिन्दुके उवास स्वगृहे पुत्रैश्चिरकालं विमूढधीः एवं विहरती चारैः सा नारी चञ्चुलाह्वयाम् आसीत् कामरता प्रीता किञ्चिदुत्क्रान्तयौवना एकदा दैवयोगेन सम्प्राप्ते पुण्यपर्वणि सा नारी बन्धुभिः साधं गोकर्णं क्षेत्रमाययौ प्रसङ्गात् सा तदा गत्वा कस्मिंश्चित् तीर्थपाधसि सस्नौ सामान्यतो यत्र तत्र बभ्राम बन्धुभिः देवालयेत कस्मिंश्चित् दैवज्ञमुखतः शुभाम् शुश्राव सत्कथां शम्भोः पुण्यां पौराणिकीं च सा
योषिताम् जारसक्तानाम् नरके यमकिङ्कराः संतप्तलोहपरिघम् क्षिपन्ति स्मरमन्दिरे इति पौराणिकेनोक्ताम् श्रुत्वा वैराग्यवर्धिनीम् कथामासीद्भयोद्विग्ना चकम्पे तत्र सा च वै कथा समाप्तौ सा नारी निर्गतेषु जनेषु च भीतारहसितम् प्राहशैवम् संवाचकम् द्विजम् चञ्चुलोवाच ब्रह्मम् स्वम् शृण्वसद्वृत्तम् अजानन्त्या स्वधर्मकम् श्रुत्वा मामुद्धरस्वामिः स्वामिन् कृपाम् कृत्वा तुलामति चरितम् सुल्भनम् पापम् मया मूढधिया प्रभो नीतम् पौंसल्यतः सर्वम् यौवनम् मदनान्धया श्रुत्वेदम् वचनम् तेज्य वैराग्य रसजृम्भितम् जाता महाभयासाहम् सकम्पातवियोगिता धिङ्मा मूढरियम् पापाम् काममोहितचेतसम् निन्द्याम् दुर्विषयासक्ताम् विमुखीम् हि स्वधर्मतः यदल्पस्य सुखस्यार्थे स्वकार्यस्य विनाशिनः महापापम् कृतम् घोरम् अजानन्त्यातिकष्टदम् यास्यामि दुर्गतिम् काम् घोराम् हा कष्टदायिनीम् कोऽज्ञो यास्यति माम् तत्र कुमार्गरतमानसाम् मरणे यमदूताम् स्तान् कथम् द्रक्ष्ये भयङ्करान् कथम् पाशैर्बलात् कण्ठे बध्यमानाभृतिम् लभे कथम् सहिष्ये नरके खण्डचोदेहकृन्तनम् यातनाम् तत्र महतीम् दुःखदाम् च विशेषतः दिवा चेष्टामिन्द्रियाणाम् कथम् प्राप्स्यामि शोचतीम् रात्रौ कथम् लभिष्येऽहम् निद्राम् दुःखपरिप्लुता हा हतास्मि च दग्धास्मि विदीनहृदयास्मि च सर्वथाहम् विनष्टास्मि पापिनी सर्वथाप्यहम् हा विधे मा महापापे तत्त्वा दुःखे मुषीम् हठात् अपैति यस्तधर्मात्वै सर्वसौख्यकरादहो शूलप्रोदस्य शैलाग्रात् पततस्तुङ्गतो द्विज यद्दुःखम् देहिनो घोरम् तस्मात् कोटिगुणम् मम अश्वमेधशतम् कृत्वा गङ्गाम् स्नात्वा शतम् समाः न शुद्धिर्जायते प्रायो मत्पापस्य गरीयतः किम् करोमि क्व गच्छामि कम् वा शरणमाश्रये कस्त्रायेत माम् लोके अस्मिन् पतन्तीम् नरकार्णवे त्वमेव मे गुरुर्ब्रह्मम् स्वम् माता त्वम् पितासि च उद्धरोद्धर माम् दीनाम् त्वमेव शरणम् गताम् सूत उवाच इति सञ्जात निर्वेदाम् पतिताश्चरणद्वये उत्थाप्य कृपया धीमान् बभाषे ब्राह्मणः सहि इति श्रीस्कान्दे शिवपुराणमाहात्म्ये चञ्चुला वैराग्यवर्णनम् नाम तृतीयोऽध्यायः। ओम् अथ चतुर्थोऽध्यायः। चञ्चुलायाः सद्गतिः। ब्राह्मण उवाच दिष्ट्या काले प्रबुद्धासि शिवानुग्रहतो वराम् इवाम् शिवपुराणस्य श्रुत्वा वैराग्यवत्कथाम् मा भैषी द्विजपत्नी त्वम् शिवस्य शरणम् व्रज शिवानुग्रहतः सर्वम् पापम् सद्यो विनश्यति वक्ष्यामि ते परम् वस्तु शिवकीर्तिसमन्वितम् भविष्यति गतिर्येन सर्वदा ते सुखावहाम् सत्कथाश्रवणादेव जाता ते मतिरीदृशी पश्चात्तापान्विता शुद्धा वैराग्यम् विषयेषु च पश्चात्तापः पापकृताम् पापानाम् निष्कृतिः परा सर्वेषाम् वर्णितम् सद्भिः सर्वपापविशोधनम् पश्चात्तापेनैव शुद्धिः प्रायश्चित्तम् करोति सः यथोपदिष्टम् सद्भिर्भि सर्वपापविशोधनम् प्रायश्चित्तमधीकृत्य विधिवन्निर्भयः पुमान् स याति सुगतिम् प्रायः पश्चात्तापेन संशयः एतत् शिवपुराणस्य कथाश्रवणतो यथा जायते चित्तशुद्धिर्हि तथान्यैरुपायतः शोध्यमानम् दर्पणम् हि यथा भवति निर्मलम् तथैतत् कथया चेतो विशुद्धिम् यात्य संशयम् विशुद्धे चेतसि शिवो नृणाम् तिष्ठति साम्बिकः ततो याति विशुद्धात्मा साम्ब शम्भोः परम् पदम् अत सर्वस्य वर्गस्यैतत्कथा साधनम् मतम् एतदर्थम् महादेवो निर्ममे त्वाग्रहादिमाम् कथया सिद्ध्यति ध्यानम् अनया गिरिजापतेः ध्यानाज्ञानम् परम् तस्मात् कैवल्यम् भवति ध्रुवम् असिद्धशङ्करध्यानः कथामेव शृणोति यः तत्प्राप्यान्य भवेत् ध्यानम् शम्भोर्यादि पराम् गतिम् एतत्कथाश्रवणतः कृत्वा ध्यानमुमापतेः ते पश्चात्तापिनः पापा बहवः सिद्धिमागताः सर्वेषाम् श्रेयसाम् बीजम् सत्कथाश्रवणम् नृणाम् यथा वर्त्मसमाराध्यम् भवबन्धगदापहम् कथाश्रवणतः शम्भोर्मनना च ततो हृदा निदिध्यासरतश्चैव चित्तशुद्धिर्भवत्यलम् अतो भक्तिर्महेशस्य पुत्राभ्याम् भवति ध्रुवम् तदनुग्रहतो दिव्या ततो मुक्तिर्न संशयः
तद्विहीनः पशुर्ज्ञेयो मायाबन्धनसत्कृतिः संसारबन्धनानैव मुक्तो भवति सद्ध्रुवम् अतो हि द्विजपत्नीत्वम् विषयेभ्यो निवृत्तधीः शृणु शम्भो कथाम् चैताम् भक्त्या परमपावनीम् शृण्वन्ध्यासत्कथामेताम् शङ्करस्य परात्मनः शुद्धिमेष्यति चेतस्ते ततो मुक्तिमवाप्स्यसि ध्यायतः शिवपादाब्जम् चेतसा निर्मलेन वै एकेन जन्मना मुक्तिः सत्यम् सत्यम् वदाम्यहम् सूत उवाच इत्युक्त्वा द्विजवरो वरश्चैव कृपार्द्रधीः तूष्णीम् बभूव शुद्धात्मा शिवध्यानपरायणः अथ बिन्दुकपत्नी सा चञ्चुलाक्वा प्रसन्नधीः इत्युक्ता तेन विप्रेण समासीद्बाष्पलोचना पपातारम् द्विजेन्द्रस्य पादयोस्तस्य हृष्टभिः चञ्चुला साञ्जलिः सा च कृतार्थास्मीत्यभाषत अधसोत्थाय सातङ्का साञ्जलिर्गद्गदाक्षरम् तमुवाच महादैवम् द्विजम् वैराग्ययुक्तुधीः चञ्चुलोवाच ब्रह्मन् चैव वरस्वामिन् धन्यस्त्वम् परमार्थदृक् परोपकारनिरतो वर्णनीयः सुसाधुषु उद्धरोद्धर माम् साधो पतन्तीम् नरकार्णवे हृत्वायाम् सुकथाम् चैवीम् पुराणार्थविजृम्भिताम् विरक्तधीरहम् जाता विषयेभ्य च सर्वतः सुश्रद्धा महती ह्येतत्पुराणश्रवणेऽधुना सूत उवाच इत्युक्त्वा साञ्जलिः सा वै सम्प्राप्य तदनुग्रहम् तत्पुराणम् श्रोतुकामा अतिष्ठत्तत्सेवने रता अदशैव वरो विप्रस्तस्मिन्नेव स्थले सुधीः सत्कथाम् श्रावयामास तत्पुराणस्य ताम् स्त्रियम् इत्थम् तस्मिन् महाक्षेत्रे तस्मादेव द्विजोत्तमात् कथाम् शिवपुराणस्य सा शुश्रावमहोत्तमाम् भक्तिज्ञानविरागानाम् वर्धिनीम् मुक्तिदायिनीम् बभूव सुकृतार्था सा श्रुत्वा ताम् सत्कथाम् पराम् सद्गुरोस्तस्य कृपया शुद्धचित्ता च सादृतम् शिवानुग्रहतः शम्भोः रूपध्यानम् अवापः इत्थम् सद्गुरुमाश्रित्य सा प्राप्त शिवसन्मतिः दध्यौ मुहुर्मुहुः शम्भोश्चिदानन्दमयम् बभुः स्नात्वा तीर्थजले नित्यम् जटावल्कलधारिणी भस्मोद्धूलित सर्वाङ्गी रुद्राक्षकृतभूषणा शिवनामजपासक्ता वाग्यतामिदभोजना गुरूपदिष्टमार्गेण सा शिवम् समतोषयत् एवम् तस्याम् चञ्चुलाया कुर्वन्त्या ध्यानमुत्तमम् बहुकालो व्यतीयाय शम्भो तत्रैव शौनक अधकालेन पूर्णेन भक्तित्रिकसमन्विता समुत्सुसर्ज देहम् स्वम् अनायासेन चञ्चुला विमानम् धृतमायान्तम् प्रेषितम् त्रिपुरारिणा दिव्यम् स्वगनसंयुक्तम् नानाशोभासमन्वितम् अथ तत्र समारूढा महेशानुचरैर्वरैः नीता शिवपुरीम् सद्यो ध्वस्त सर्वमलाचसाम् दिव्यरूपधरा दिव्या दिव्यावयवशालिनीम् चन्द्रार्धशेखरा गौरी विलसद्दिव्यभूषणा गत्वा तत्र महादेवम् सा ददर्श त्रिलोचनम् विष्णुब्रह्मादिभिर्देवैः सेव्यमानम् सनातनम् गणेशभृङ्गि नन्दी च वीरभद्रेश्वरादिभिः उपास्यमानम् सद्भक्त्या कोटिसूर्यसमप्रभम् नीलग्रीवम् पञ्चवक्त्रम् त्र्यम्बकम् चन्द्रशेखरम् वामाङ्गे बिभ्रतम् गौरीम् विद्युत्पुञ्जसमप्रभाम् कर्पूरगौरम् गौरीशम् सर्वालङ्कारधारिणम् सितभस्मलसद्देहम् सितवस्त्रम् महोज्ज्वलम् दृष्ट्वैवम् शङ्करम् नारी सममोदाति चञ्चुला सुसम्भ्रमान्महाप्रीता प्रणनाम पुनः पुनः साञ्जलिः सा मुदा प्रेम्णा सन्तुष्टा च विनीतका आनन्दासु जलैर्युक्ता रोमहर्षसमन्विता अथ सा वै करुणया पार्वत्या शङ्करेण च समानीतोपकण्ठम् हि पुदृष्ट्या च विलोकिता पार्वत्या सा कृता प्रीत्या स्वसखी दिव्यरूपिणी दिव्यसौख्यान्विता तत्र चञ्चुला बिन्दुकप्रिया तस्मिल्लोके परानन्दघनज्योतिशिशाश्वते लब्ध्वा निवासमचलम् लेभे सुखमनाहतम् इति श्रीस्कान्दे शिवपुराणमाहात्म्ये चञ्चुला सद्गतिवर्णनम् नाम चतुर्थोऽध्यायः। ओम् अथ पञ्चमोऽध्यायः। बिन्दुकसद्गतिः। शौनक उवाच सूतसूतमहाभागधन्यस्त्वम् शिवसक्तधीः श्राविदेयम् कथास्माकम् अद्भुता भक्तिवर्धिनी तत्र गत्वा किम् चकार चञ्चुला प्राप्तसद्गतिः तत्त्वम् वद विशेषेण तत्पतेश्च महामते। सूत उवाच सा कदाचित् उमाम् देवीम् उपगम्य प्रणम्य च सुतुष्टावकरौ बद्ध्वा परमानन्दसम्प्लुता चञ्चुलोवाच गिरिजे स्कन्दमातस्तम् सेविता सर्वदा नरैः
सर्वसौख्यप्रदे शम्भुप्रिये ब्रह्मस्वरूपिणी विष्णुब्रह्मादिभिः सेव्या सगुणा निर्गुणापि च त्वमाद्या प्रकृतिः सूक्ष्मा सच्चिदानन्दरूपिणी सृष्टिस्थितिलयकरी त्रिगुणा त्रिसुरालया ब्रह्मविष्णुमहेशानां सुप्रतिष्ठाकरा परा। सूत उवाच इति स्तुत्वा महेशीं तां चञ्चुलां प्राप्तसद्गतिः विररामनतस्कन्धा प्रेमपूर्णाश्रुलोचना ततः सा करुणाविष्टा पार्वती शङ्करप्रिया तामुवाच महाप्रीत्या चञ्चुलां भक्तवत्सला। पार्वत्युवाच चञ्चुले सखि सुप्रीता नया स्तुत्यास्मि सुन्दरी किं याचसे वरं ब्रूहि नादेयं विद्यते तव। सूत उवाच इत्युक्त्वा सा गिरिजया चञ्चुला सुप्रणम्यतां पर्यपृच्छत सुप्रीत्या साञ्जलिर्नतमस्तका। चञ्चुलोवाच मम भर्ताधुना क्वास्ते नैव जानामि तद्गतिं तेन युक्ता यथाहं वै भवामि गिरिजेनघे तथैव कुरु कल्याणी कृपया दीनवत्सले। महादेवी महेशानी भर्ता मे वृषलीपतिः मत्तः पूर्वं मृतः पापी न जाने कां गतिं गतः। सूत उवाच इत्याकर्ण्यवचस्तस्यां चञ्चुलाया हि पार्वती प्रत्युवाच सुसम्प्रीत्या गिरिजा नयवत्सला। गिरिजोवाच सुते भर्ता बिन्दुगाक्वो महापापी दुराजयः वेश्या भोगी महामूढो मृत्वा स नरकं गतः भुक्त्वा नरकदुःखानि विविधान्यमिदाः समाः पापशेषेण पापात्मा विम्भे जातः पिशाचकः इदानीं स पिशाचोऽस्ति नानाक्लेशसमन्वितः तत्रैव वादभुक्दुष्टः सर्वकष्टवः सदा। सूत उवाच इति गौर्यावच श्रुत्वा चञ्चुला सा शुभव्रता पतिदुःखेन महता दुःखितासीतदा किल समाधाय ततश्चित्तं सुप्रणम्य महेश्वरीं पुनः पप्रच्छ सा नारी हृदयेन विदूयता। चञ्चुलोवाच महेश्वरी महादेवी कृपां कुरु ममोपरि समुद्धरपतिं मेद्य दुष्टकर्मकरं खलं केनोपायेन मे भर्ता पापात्मा स कुबुद्धिमान् सद्गतिं प्राप्नुया देवी तद्वदाशु नमोऽस्तु ते। सूत उवाच इत्याकर्ण्यवचस्तस्याः पार्वती भक्तवत्सला प्रत्युवाच प्रसन्नात्मा चञ्चुलां स्वसखीं च तां। पार्वत्युवाच शृणुयाद् यदि ते भर्ता पुण्यां शिवकथां परां निश्चीर्य दुर्गतिं सर्वां सद्गतिं प्राप्नुयादिति। इति गौर्यावच श्रुत्वा अमृताक्षरमथादरात् कृताञ्जलिर्नतस्कन्धा प्रणनाम पुनः पुनः तत्कथा श्रवणं भर्तुः सर्वपापविशुद्धये सद्गतिप्राप्तये चैव प्रार्थयामास तां तदा। सूत उवाच तया मुहुर्मुहुर्नार्या प्रार्थ्यमाना शिवप्रिया गौरी कृपान्वितासीत् सा महेशी भक्तवत्सला अत तुम्बुरुमाहूय शिवसत्कीर्तिगायकं प्रीत्या गन्धर्वराजं हि गिरिकन्येदमब्रवीत्। गिरिजोवाच हे तुम्बुरो शिवप्रीत मम मानसकारक सहानया विन्ध्यजैलं भद्रं ते गच्छ सत्वरम् आस्ते तत्र महाघोरः पिशाचो अतिभयङ्करः तद्वृत्तं शृणु सुप्रीत्यादितः सर्वं ब्रवीमि ते। पुरा भवे पिशाचः बिन्दुगाह्वो भवद्विजः अस्या नार्यापतिर्दुष्टो मत्सख्या वृषलीपतिः स्नानसन्ध्याक्रियाहीनो अशौचः क्रोधविमूढधीः दुर्भक्षो सज्जनद्वेषी दुष्परिग्रहकारकः हिंसकः शस्त्रधारी च सव्यहस्तेन भोजनी दीनानां पीडकः क्रूरः परवेश्मप्रदीपकः चाण्डालभिरतो नित्यं वेश्या भोगी महाकलः स्वपत्नीत्याकृत्पापी दुष्टसङ्गरतस्तदा तेन वेश्याकुसङ्गेन सुकृतं नाशितं महत् वित्तलोभेन महिषी निर्भया जारिणी कृता आमृत्योऽसु दुराचारी कालिने धनं गतः ययौ यमपुरं घोरं भोगस्थानं हि पापिनां तत्र भुक्त्वा स दुष्टात्मा नरकानि बहूनि च इदानीं स पिशाचोऽस्ति विन्ध्येद्रौ पापभुक्खलः तस्याग्रे परमां पुण्यां सर्वपापविनाशिनीं दिव्यां शिवपुराणस्य कथां कथय यत्नतः धृतं शिवपुराणस्य कथा श्रवणतः परात् सर्वपापविशुद्धात्मा हास्यति प्रेततां चितः मुक्तं च दुर्गतेस्तं वै बिन्दुगं त्वं पिशाचकं मदाज्ञया विमानेन समानय शिवान्तिकम्। सूत उवाच इत्यादिष्टो महेशान्यां गन्धर्वेन्द्रश्च तुम्बुरुः मुदेतीव मनसि भाग्यं निजमवर्णयत् आरुह्य सुविमानं स सत्यादत्प्रियया सह ययो विन्ध्याचले सोरं यत्रास्ते नारदप्रियः तत्रापश्यत् पिशाचं तं महाकायं महाहनुं प्रहसन्तं रुदन्तं च वल्गन्तं विकटाकृतिं
बलाज्जग्राहतं पाशैः पिशाचं चातिभीकरम् तुम्बुरु शिवसत्कीर्तिर्गायकश्च महाबली अतो शिवपुराणस्य वाचनार्थं स तुम्बुरुः निश्चित्य रचनां चक्रे महोत्सवसमन्विताम् पिशाचं तारितुं देव्याः शासना तुम्बुरुर्गतः विन्ध्यं शिवपुराणं स ह्यद्रिं श्रावयितुं परम् इति कोलाहलो जातः सर्वलोकेषु वै महान् तत्र तच्छ्रवणाताययुर्देवर्षयो धृतम् समाजस्तत्र परमो अद्भुतश्चासीत् शुभावहः तेषां शिवपुराणस्यागतानां श्रोतमादरात् पिशाचमधतं पाशैर्बद्ध्वा समुपवेश्य च तुम्बुरुर्वल्लहीयस्तो जगौ गौरीपथे कथाम् आरभ्य संहितामाद्यां सप्तमी संहितावधि स्पष्टं शिवपुराणं हि समाहात्यं समावदत् श्रुत्वा शिवपुराणं तु सप्तसंहितमादरात् बभूवुः सुकृतार्थास्ते सर्वे श्रोतार एव हि स पिशाचो महापुण्यं श्रुत्वा शिवपुराणकम् विधूय कलुषं सर्वं जहौ पैशाचिकं वपुः दिव्यरूपो बभूवाचु गौरवर्णसितांशुकः सर्वालङ्कारदीप्ताङ्गत्रिनेत्रश्चन्द्रशेखरः दिव्यं दिव्यवपुर्भूत्वा तया स निजकान्तया जगौ स्वयमपि श्रीमां चरितं पार्वतीपतेः तद्वधूम् इति सन्दृष्ट्वा सर्वे देवर्षयश्च ते बभूवुर्विस्मिताश्चित्ते परमानन्दसंयुताः सुकृतार्था महेशस्य श्रुत्वा चरितमद्भुतम् स्वं स्वं धामयुः प्रीत्या संशन्तः शाङ्करं यजः बिन्दुगस्वपि दिव्यात्मा सुविमानस्थितः सुखी स्वकान्ता पार्श्वगः श्रीमान् शुशुभे अतीव खस्थितः अध गायन् महेशस्य सुगुणान् सुमनोहरान् स तुम्बुरुर्जगामासु सकान्तः शाङ्करं पदम् सुसत्कृतो महेशेन पार्वत्या च स बिन्दुकः स्वगणश्च कृतः प्रीत्या सा भवद्गिरिजा सखी तस्मिन् लोके परानन्दे घनज्योतिषि शाश्वते लब्ध्वा निवासमचलं लभते परमं सुखम् इत्येतत् कथितं पुण्यम् इतिहासम् अघापहम् शिवाशिवपरानन्दं निर्मलं भक्तिवर्धनम् इदं शृणुयाद्भक्त्या कीर्तयेद्वासमाहितः स भुक्त्वा विपुलान् भोगान् अन्ते मुक्तिमवाप्नुयात् इति श्रीस्कान्दे शिवपुराणमाहात्म्ये बिन्दुकसद्गतिवर्णनं नाम पञ्चमोऽध्यायः अथ षष्ठोऽध्यायः ॐ शिवपुराणश्रवणविधिः शौनक उवाच सूतसूतमहाप्राज्ञव्यासशिष्य नमोऽस्तु ते धन्यस्त्वं शयवर्योऽसि वर्णनीयमहद्गुणः श्रीमच्छिवपुराणस्य श्रवणस्य विधिं वद येन सर्वं लभेत् श्रोता सम्पूर्णं फलमुत्तमम् सूत उवाच अथ ते सम्प्रवक्ष्यामि सम्पूर्णफलहेतवे विधिं शिवपुराणस्य शौनक श्रवणे मुने दैवज्ञं च समाहूय सन्तोषि च जनान्वितः मुहूर्तं शोधयेत् शुद्धं निर्विघ्नेन समाप्तये वार्ता प्रेष्या प्रयत्नेन देशे देशे च सा शुभा भविष्यति कथा शैवी आगन्तव्यं शुभार्थिभिः दूरे हरिकथा केचिद्दूरे शङ्करकीर्तनाः स्त्रियः शूद्रादयो ये च बोधस्तेषां भवेद्यतः देशे देशे शाम्भवाये कीर्तनश्रवणोत्सुकाः तेषाम् आनयनं कार्यं तत्प्रकारार्थमादरात् भविष्यति समाजोऽत्र साधूनां परमोत्सवः पारायणे पुराणस्य शैवस्य परमाद्भुतः श्रीमच्छिवपुराणाह्व रसपानाय चादरात् आयात्वरं भवन्तश्च कृपया प्रेमतत्पराः नावकाशो यदि प्रेम्णा गन्तव्यं दिनमेककम् सर्वदा गमनं कार्यं दुर्लभा च क्षणस्थितिः तेषाम् आह्वानमेवं हि कार्यं स विनयं मुदा आगतानां च तेषां हि सर्वदा कार्य आदरः शिवालये च तीर्थे वा वने वापि गृहेऽथवा कार्यं शिवपुराणस्य श्रवणस्थलमुत्तमम् कार्यं संशोधनं भूमेर्लेपनं धातुमण्डनं विचित्ररचना दिव्या महोत्सवपुरःसरम् गृहोपस्करमुद्धृत्य निखिलं तदयोग्यकम् एकान्ते गृहकोणे चादृश्ये यत्नान् निवेशयेत् कर्तव्यो मण्डपोत्युच्चैः कदलीस्तम्भमण्डितः फलपुष्पादिभिः सम्यक् विश्वग्वैतानराजितः चतुर्दिक्षु ध्वजारोपः स पताकः सुशोभनः सुभक्तिः सर्वथा कार्या सर्वानन्दविधायिनी सङ्कल्प्यमासनं दिव्यं शङ्करस्य परात्मनः वक्तुश्चापि तथा दिव्यमासनं सुखसाधनं श्रोतॄणां कल्पनीयानि सुस्थलानि यथा रथः अन्येषां च सलान्येव साधारणतया मुने विवाहे यादृशं चित्तं
तादृशम् कार्यमेव हि अन्या चिन्ता विनिर्वार्या सर्वा शौनकलौकिकी उदङ्मुखो भवेद्वक्ता श्रोता प्राग्वदनस्तथा व्युत्क्रमः पादयोर्ज्ञेयो विरोधो नास्ति कश्चन अथवा पूर्वदिज्ञेया पूज्यपूजकमध्यतः अथवा सम्मुखम् वक्तुः श्रोतॄणाम् आननम् स्मृतम् व्यासासनसमारूढो यदा पौराणिको द्विजः असमाप्तौ प्रसङ्गस्य नमस्कुर्यान्न कस्यचित् बालो युवाधवृद्धो वा दरिद्रो वापि दुर्बलः पुराणज्ञ सदा वन्द्यः पूज्यश्च सुकृतार्थिभिः नीचबुद्धिम् न कुर्वीत पुराणज्ञे कदाचन यस्य वक्त्रोद्गता वाणी कामधेनुशरीरिणाम् गुरुवत्सन्ति भावो जन्मतो गुणतश्च वै परो गुरुः पुराणज्ञस्तेषाम् मध्ये विशेषतः भवकोटिसहस्रेषु भूत्वा भूत्वा अवसीदताम् यो ददाति पराम् मुक्तिम् कोऽन्यस्तस्मात् परो गुरुः पुराणज्ञ शुचिर्दक्षः शान्तो विजितमत्सरः साधुः कारुण्यवान् वाग्मी वदेत् पुण्यकथामिमाम् आसूर्योदयमारभ्य सार्धद्विप्रहरान्तकम् कथा शिवपुराणस्य वाच्या सम्यक् सुधीमता ये धूर्ता ये च दुर्वृत्ता ये चान्ये विजिगीषवः तेषाम् कुटिलवृत्तीनामग्रे नैव वदेत् कथाम् न दुर्जनसमाकीर्णे न तु दस्यु समावृते देशेन धूर्तसदने वदेत् पुण्यकथामिमाम् कथा विराम कर्तव्यो मध्याह्ने हि मुहूर्तकम् फलमूत्रोत्सर्जनातम् तत्कथा कीर्तना नरैः वक्त्रा क्षौरम् हि संस्कार्य दिनादर्वाग्व्रताप्तये कार्यम् संक्षेपतो नित्यकर्म सर्वम् प्रयत्ततः वक्तुः पार्श्वे सहायार्थस्मन्यम् स्थाप्यस्तथाविधः पण्डितः संशयच्छेत्ता लोकबोधनतत्परः कथा विघ्नविनाशार्थम् गणनाथम् प्रपूजयेत् कथाधीशम् शिवम् भक्त्या पुस्तकम् च विशेषतः कथाम् शिवपुराणस्य शृणुयात् आदरात् सुधीः श्रोतासु विधिना शुद्धः शुद्धचित्तप्रसन्नधीः अनेककर्म विभ्रान्तः कामादिषड्विकारवान् स्त्रैणः पाखण्डवादी च वक्ता श्रोता न पुण्यभाग् लोकचिन्ताम् धनागारपुत्रचिन्ताम् युधस्य च कथाचित्तशुद्धमतिः सलभेत् फलमुत्तमम् श्रद्धा भक्तिसमायुक्ता नान्यकार्येषु लालतः वाग्यताशुचयो व्यग्राः श्रोतारः पुण्यभागिनः अभक्ता ये कथाम् पुण्याम् शृण्वन्तीमाम् नराधमाः तेषाम् श्रवणजम् नासी फलम् दुःखम् भवे भवे असम्पूज्य पुराणम् ये यथाशक्त्या ह्युपायनैः शृण्वन्तीमाम् कथाम् मूढाः स्युर्दरिद्रा न पावनाः कथायाम् कथ्यमानायाम् गच्छन्तन्यत्र ये नराः भोगान्तरे प्रणश्यन्ति तेषाम् दारादिसम्पदः सोष्णीशमस्तकाये च शृण्वन्तीमाम् कथाम् नराः तत्पुत्र च प्रजायन्ते पापिनः कुलदूषकाः ताम्बूलम् भक्षयन्तो ये शृण्वन्तीमाम् कथाम् नराः स्वविष्टाम् खादयन्त्येतान् नरके यमकिङ्कराः ये च तुङ्गासनारूढा शृण्वन्तीमाम् कथाम् नराः भुक्त्वा ते नरकान् सर्वाम् ततः काका भवन्ति ये वीराद्यासनारूढाः शृण्वन्तीमाम् कथाम् शुभाम् भुक्त्वा ते नरकान् सर्वान् विषवृक्षा भवन्ति वै असम्प्रणम्य भक्तारम् कथाम् शृण्वन्ति ये नराः भुक्त्वा ते नरकान् सर्वान् भवन्त्यर्जुनपादपाः अनाथुराचयाना ये शृण्वन्तीमाम् कथाम् नराः भुक्त्वा ते नरकान् सर्वान् भवन् यजगरादयः वक्तुः समासनारूढा ये शृण्वन्ति कथामिमाम् गुरुतल्पसमम् पापम् प्राप्यते नारकैः सदा ये निन्दन्ति च वक्तारम् कथाम् चेमाम् सुपावनीम् भवन्ति शुनका भुक्त्वा दुःखम् जन्मशतम् हिते कथायाम् वर्तमानायाम् दुर्वादिम् ये वदन्ति भुक्त्वा ते नरकान् घोरान् भवन्ति गर्दभाततः कदाचिन्नापि शृण्वन्ति कथामेताम् सुपावनीम् भुक्त्वा ते च नरकान् घोरान् भवन्ति वनसूकराः कथायाम् कीर्त्यमानायाम् विघ्नम् कुर्वन्ति ये खलाः कोट्यब्दम् नरकान् भुक्त्वा भवन्ति ग्रामसूकराः एवम् विचार्य शुद्धात्मा श्रोता वक्तृसुभक्तिमान् कथाश्रवणहेतोर्हि भवेत् प्रीत्योजितसुधीः कथा विघ्नविनाशातम् गणेशम् पूजयेत् पुरा नित्यम् सम्पाद्य संक्षेपात् प्रायश्चित्तम् समाचरेत् नवग्रहां च सम्पूज्य सर्वतो भद्रदैवतम् शिवपूजोक्तविधिना पुस्तकम् तत्समर्चयेत् पूजनान्ते महाभक्त्या करौ बद्ध्वा विनीतकः साक्षात् शिवस्वरूपस्य पुस्तकस्य स्तुतिम् चरेत् श्रीमच्छिवपुराणास्य प्रत्यक्षस्त्वम् महेश्वरः श्रवणार्थम् स्वीकृतोऽसि सन्तुष्टो भव वै मयि मनोरथो मदीयोऽयम् कर्तव्य सफलस्त्वया
निर्विघ्नेन सुसम्पूर्णं कथाश्रवणमस्तु मे भवाभ्यमग्नं दीनं मां समुद्धर भवार्णवात् कर्मग्राहगृहीताङ्गं दासोऽहं तव शङ्कर एवं शिवपुराणं हि साक्षात् शिवस्वरूपकं स्तुत्वा दीनवचः प्रोच्य वक्तुः पूजां समारभेत् शिवपूजोक्तविधिना वक्तारं च समर्चयेत् सपुष्पवस्त्रभूषाभिर्धूपदीपादिनार्चयेत् तदग्रे शुद्धचित्तेन कर्तव्यो नियमस्तदा आसमाप्ति यथाशक्त्या धारणीयस्सु यत्तदः व्यासरूपप्रबोधाग्र्य शिवशास्त्रविशारद एतत्कथाप्रकाशेन मदज्ञानं विनाशय वर्णं पञ्चविप्राणां कार्यं वैकस्य भक्तिदः शिवपञ्चार्णमन्त्रस्य जपकार्यस्य तैः सदा इत्युक्तस्ते मुने भक्त्या कथाश्रवणसद्विधिः श्रोतॄणां चैव भक्तानां किमन्यत् श्रोतुमिच्छति इति श्रीस्कान्दे शिवपुराणमाहात्म्ये श्रवणविधिवर्णनं नाम षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। ॐ शिवपुराणश्रवणवृदिनां विधिनिषेधवक्तृपूजनवर्णनं। शौनक उवाच सूतसूतमहाप्राज्ञ धन्यस्त्वं शैवपुङ्गव श्रावितेयं कथास्माकम् अद्भुता च शुभावः पुंसां शिवपुराणस्य श्रवणव्रतिना मुने सर्वलोकहितार्थाय दयया नियमं वद। सूत उवाच नियमं शृणु सद्भक्त्या पुंसां तेषां च शौनक नियमा सत्कथां श्रुत्वा निर्विघ्न फलमुत्तमम् पुंसां दीक्षाविहीनानां नाधिकारकथाश्रवे श्रोतुकामैरतो वक्तुर्दीक्षाग्राह्या न तैर्मुने ब्रह्मचर्यम् अधः सुप्तिः पत्रावल्यां च भोजनं कथासमाप्तौ भक्तिं च कुर्यान्नित्यं कथाव्रती आसमाप्तपुराणं हि समुपोष्य सुशक्तिमान् शृणुयाद्भक्तिदः शुद्धः पुराणं चैवमुत्तमं घृतपानं पयःपानं कृत्वा वा शृणुयात् सुखं फलाहारेण वा श्राव्यमेकभुक्तं न वाहि तत् एकवारं हविष्यानं भुञ्ज्यात् एतत्कथाव्रती सुखसाध्यं यथा स्यात् तत् श्रवणं कार्यमेव च भोजनं सुकरं मन्ये कथासु श्रवणप्रदं नोपवासो वरश्चेत् स्यात् कथाश्रवणविघ्नकृत् गरिष्ठं द्विदलं दग्धं निष्पावां च मसूरिकां भावदुष्टं पर्युचितं जग्ध्वा नित्यं कथाव्रती वार्ताकं च कलिन्दं च पिचण्डं मूलकं तथा कूष्माण्डं नालिकेरं च मूलं जग्ध्वा कथाव्रती पलाण्डुं लशुनं हिङ्गुं गृञ्जनं मादकं हि तत् वरतून्यामिषां संज्ञानि वर्जयेद्य कथाव्रतीं कामादिषड्विकारं च द्विजानां च विनिन्दनं पतिव्रता सतां निन्दां वर्जयेद्य कथाव्रतीं रजस्वलां न पश्येज पतितान्न वदेत् कथां द्विजद्विषो वेदवर्ज्यान्न वदेद्य कथाव्रतीं सत्यं शौचं दया मौनम् आर्जवं विनयं तथा औदार्यमनसश्चैव कुर्यात् नित्यं कथाव्रतीं निष्कामश्च सकामश्च नियमा शृणुयात् कथां सकामः काममाप्नोति निष्कामो मोक्षमाप्नुयात् दरिद्रश्च क्षयी रोगी पापी निर्भाग्य एव च अनपत्योऽपि पुरुषः शृणुयात् सत्कथामिमां काकबन्ध्यादयः सप्तविधा अपि खलस्त्रियः स्रवद्गर्भा च या नारी ताभ्यां श्राव्या कथापरा सर्वैस्त्रश्रवणं कार्यं स्त्रीभिः पुंभिश्च यत्तदः एतच्छिवपुराणस्य विधिना च कथा मुने एतच्छिवपुराणस्य पारायणदिनानि वै अत्युत्तमानि बोध्यानि कोटियज्ञसमानि च एतेषु विधिना दत्तं यदल्पम् अपि वस्तु हि दिवसेषु वरिष्ठेषु तदक्षय्यफलं लभेत् एवं कृत्वा व्रतविधिं श्रुत्ते मां परमां कथां परानन्दयुधः श्रीमानुद्यापनसमथाचरेत् एतत् उद्यापनविधिश्चतुर्दश्याः समो मतः कार्यसद्वदनाढ्यैश्च तदुक्तफलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायो नोद्यापनग्रहः श्रवणेनैव पूतास्ते निष्कामाः शाम्भवा मताः एवं शिवपुराणस्य पारायणमखोत्सवे समाप्ते श्रोतृभिर्भक्त्या पूजा कार्या प्रयत्नतः शिवपूजनवत्सम्यक् पुस्तकस्य पुरोः मुने पूजाकार्यासु विधिना वक्तुश्च तदनन्तरं पुस्तकाच्छादनार्थं हि नवीनं चासनं शुभं समर्चयेद् दृढं दिव्यं बन्धनार्थं च सूत्रकं पुराणार्थं प्रयच्छन्ति ये सूत्रं वसनं नवं योगिनो ज्ञानसम्पन्नास्ते भवन्ति भवे भवे वक्त्रे दद्यान् महार्हाणि वस्तूनि विविधानि च वस्त्रभूषणपात्राणि द्रव्यं बहुविधेचतः आसनातं प्रयच्छन्ति पुराणस्य च ये नराः कम्बलाजिनवासांसि
मञ्चम् फलकमेव च स्वर्गलोकम् समासाद्य भुक्त्वा भोगान्यथेप्सितान् चित्वा ब्रह्मपदे कल्पम् यान्ति शैवपदम् ततः एवम् कृत्वा विधानेन पुस्तकस्य प्रपूजनम् वक्तुश्च भुवि शार्दूलमहोत्सवपुरःसरम् सहायार्थम् स्थापितस्य पण्डितस्य प्रपूजनम् कुर्या तदनुसारेण किञ्चित् ऊनम् धनादिभिः समागतेभ्यो विप्रेभ्यो दद्यात् अन्नम् धनादिकम् महोत्सवप्रकर्तव्यो गीतैर्वाद्यै च नर्तनैः विरक्तश्च भवेत् श्रोता परे हनिविधेचतः गीता वाचा शिवेनोक्ता रामचन्द्राय या मुने गृहस्थश्चेद्भवेत् श्रोता कर्तव्यस्तेन धीमता होमः शुद्धेन हविषा कर्मणस्तस्य शान्तये रुद्रसंहितया होमप्रतिश्लोकेन वा मुने गायत्र्यास्तन्मयत्वा च पुराणस्यास्य तत्त्वतः अथवा मूलमन्त्रेण पञ्चवर्णेन शैवतः होमाशक्तो बुधो होम्यम् अविर्दद्याद्विजायतत् दोषयोः प्रथमार्थम् च न्यूनताधिकताख्ययोः वदे च शृणुयाद्भक्त्या शिवनामसहस्रकम् तेन स्यात् सफलम् सर्वम् सुफलम् नात्र संशयः यतो नास्यधिकम् त्वस्मात् त्रैलोक्ये वस्तु किञ्चन एकादशमितान् विप्रान् भोजयेन्मधुपायसैः दद्यात्तेभ्यो दक्षिणा च व्रतपूर्णत्वसिद्धये शक्तौ फलत्रयमितः स्वर्णेन सुन्दरम् मुने सिंहम् विधाय तत्राच पुराणस्य शुभाक्षरम् लिखितम् वापि संस्थाप्य विधिना पुमान् सम्पूज्य वाहनादि च शुभचारैः सदक्षिणम् वस्त्रभूषणगन्धाद्यैः पूजिताय यदात्मने आचार्याय सुधीर्धद्या शिवसन्तोषहेतवे तेन दानप्रभावेन पुराणस्यासि शौनक सम्प्राप्यानुग्रहम् शैवम् मुक्तः स्यात् भवबन्धनात् एवम् कृते विधाने च श्रीमच्छिवपुराणकम् सम्पूर्णफलदम् स्याद्वै भुक्तिमुक्तिप्रदायकम् इति ते कथितम् सर्वम् किम् भूयः श्रोतुमिच्छसि श्रीमच्छिवपुराणस्य माहात्म्यम् सर्वकामदम् श्रीमच्छिवपुराणम् तु पुराणतिलकम् स्मृतम् महच्छिवप्रियम् रम्यम् भवरोगनिवारणम् हे जन्मभाजः खलु जीवलोके एवै सदा ध्यानरताः शिवस्य वाणी गुणान् स्तौति कथाम् शृणोति श्रोत्रद्वयम् ते भवमुत्तरन्ति सकलगुणविभेदैर्नित्यमस्पष्टरूपम् जगति च बहिरन्तर्भासमानम् महिम्ना मनसि च बहिरन्तर्वाङ्मनोवृत्तिरूपम् परमशिवमनन्तानन्दसान्द्रम् प्रपद्ये इति श्रीस्कान्दे महापुराणे सनत्कुमारसंहितायाम् श्रीशिवपुराणश्रवणव्रतिनाम् विधिनिषेधपुस्तकवक्तृपूजनवर्णनम् नाम सप्तमोऽध्यायः समाप्तमिदम् श्रीशिवपुराणमाहात्म्यम् ஓம் தத்சத். இப்போ இந்த ஸ்ரீ சிவமகாபுராண மகாத்மியம் ஸ்காந்த சனத்குமார சமிதையில சொன்னது பூர்த்தி. இனிமே நாம ஸ்ரீ சிவமகாபுராணத்துடைய மூல பாராயணத்தை ஆரம்பிப்போம். அதுல முதலாவது வித்யேஸ்வர சம்ஹிதை, அது அடுத்து. ஓம்